Ali. वक्रतुंड महाकाय फिर पानी गिर रहा है, मुझे लगता है मम्मी पापा उधर ही होंगे अभी। हाँ। मम्मी पापा उधर ही होंगे अभी। हाँ, अभी उधर ही है। तभी तो हमको लेट हो जाता है। हम्म। गजाननं भूतगणाधिसेवितं कपितजम्बुफलचारुभक्षणं उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कज। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणी नमोऽस्तुते। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता, नमस्तस्यै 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 नमः। या कुन्देन्दुसारावृतकला, या सुभद्रवस्त्रावृता, या वीणावरदण्डमण्डितकरा, या श्वेतपद्माश। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं श्रीशमेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं वन्दे विष्णुपदं महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी हरिप्रियं नमस्तुभ्यं आनन्दाय। बीच में मत बोलना, हमको हंसाना मत, ठीक है? प्रातः स्मरामि गणनाथमनाथबन्धुं सिन्दूरपरिपूरशोभितगण्डयुग्मुदण्डविघ्नं परिखण्डचन्दनमाखण्डलादिसुरनायकवृन्दबन्धं। प्रातः स्मरामि भवभीतिमार्तिनाशं नारायणं गरुडवाहनां भुजनाभं ग्रहाभिभूतवरवारणं मुक्तिहेतुं चक्रायुधं तरुणवारिजपत्रनेत्रं। प्रातः स्मरामि भवभीतिहरं सुरेशं गङ्गाधरं वृषवाहनाम्बिकेशं खड्वाङ्गशूलभरताभयहस्तमीशं संसाररोगहरमौषधं देव्यम्। प्रातः स्मरामि शरदिन्दुक्रोजलोभां सदत्रमनुकुण्डलहारभूषां दिव्यायुर्धोजितसुनीलसहस्रहस्तां रक्तोपलाभचरणां भवतीं परेशाम्। प्रातः स्मरामि खलु तत् सवितुर्वरेण्यं रूपं हि मण्डलमृज्योतनुर्यसि सामान्यस्य किरणाप्रभादिहेतुं ब्रह्मारात्मकलक्ष्यचिन्त्यरूपं ब्रह्मा मुरारिस्त्रिपुरान्तकारी पाणि भानुः शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभात। भृगु वसिष्ठ कुरुतरं पुलहस्तस्य पुलहश्च गौतमरेन्द्रो मरीचि दक्ष कुर्वन्तु सर्वे मम सुप्रभात। सन्तकुमार सनकसनन्दन सनातन्योऽपि असुरपिङ्गलौ च सप्तस्वरा सप्तसरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। सप्तार्णवा सप्तकुलाचलाश्च सप्तर्षयो नानि सप्तपुराधिकृत्वा भुवनानि सप्त कुर्वन्तु सर्वे मम सुप्रभात। पृथिवी सगन्धा सरसास्तापः स्पर्शी च वायुर्ज्वलितं च तेज नभसततं महता सहैव कुर्वन्तु सर्वे मम सुप्रभातम्। इति तं प्रभाते परमं पवित्रं पठेत स्मरेत शृणुयात् च भक्त्या दुःस्वप्ननाशी सत्त्वः सुप्रभातं भवेत् नित्यसु भगवत्प्रसादात्। पुण्यश्लोको नलराजा पुण्यश्लोको जनार्दन पुण्यश्लोको च वैदेही पुण्यश्लोको युधिष्ठिर स्वस्थाम बलिर्व्यासो हनुमान् स विभीषण कृपा परशुरामश्च सप्तैत चिरञ्जीविन सप्तैतान् संस्मरे नित्यं मार्कण्डेयथमा तथाष्टमं जीवेद् वर्षितं सग्रमापि मृत्युविवर्जितः कर्कोटकस्य नागस्य दमन्त्यानलस्य च ऋतुपर्णस्य राजर्षि कीर्तनं कलिनाशनं। प्रह्लाद नारद पराशर पुण्डरीकाव्य साम्बरी सुख शौनक भीष्म दल्यवान रुक्मान्दार्जुन वशिष्ठ विभीषणादीन पुण्यानामि भग परं भागवतान् नमामि। धर्मो विवर्धति युधिष्ठिर कीर्तनेन पापं प्रणश्यति वृकोदर कीर्तनेन शत्रो विनश्यति धनञ्जय कीर्तनेन माद्रीसुतः कथयथां न भवन्ति रोगाः। वाराणस्यां भैरवो देव संसार भयनाशनानेक कृतं पापं स्मरन् विनश्यति। वाराणस्यां पूर्वभागे व्यासो नारायण स्वयं तस्य स्मरणमात्रेण ज्ञानी ज्ञानवान् भवेत्। वाराणस्यां पश्चिमे भागे भीमचण्डी महासती तस्य स्मरणमात्रेण सर्वदा विजयी भवेत्। वाराणस्यां उत्तरे भागे समन्तूनां वैद्विजः तस्य स्मरणमात्रेण धनो धनवान् भवेत्। वाराणस्यां दक्षिणे भागो मुक्तूनां ब्राह्मण तस्य स्मरणमात्रेण दुःस्वप्नः सुस्वप्नो भवेत्। उमा उषा च वैदेही रमा गङ्गेति पञ्चकं प्रातरेव पठे नित्यं सौभाग्यं वर्धते सदा सोमनाथो वैद्यनाथो धन्वन्तरिरथास्मिनो पञ्चैतान् स्मरे नित्यं व्याधिस्तस्य न जायते कपिलः काली अनन्तो वासुकी पञ्चैतान् स्मृतो नित्यं विश्वादा न जायते हरं हरिं हरिश्चन्द्रं हनुमतं हलायुधं पञ्चकं वया स्मरे नित्यं घोरसङ्कटनाशनम् आदित्यश्च उपेन्द्रश्च चक्रपाणि महेश्वरदण्डपाणि वृतापि स्यात् सुत्रीडबाधा न बाधते वसुवरुणो रामो सरस्वती च सागर पंचैतान् संस्मरेते यस्तु। त्रिशा तस्य न बाधिते। सनत्कुमार देवर्षि शुक भीष्म पलवंगमाः पंचैताः स्मृतो नित्यं।